Please do subscribe to Prajabheri News Channel. अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिने श्रियं देवीमुपह्वये श्रीर्मा देवेरुषता तां सुस्मितां हिरण्यप्राकारामाद्यां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां नोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां पान्द्रणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तवमुक्षोत्थबीजः तस्य फलानितपसानन्दमायान्तरायाश्च वाक्या अलक्ष्मीः उपैतुमां देवसतस्कीर्तिश्चमनिभूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु क्षुत्पिपासां ज्येष्ठां लक्ष्मीं नाशयाम्यः अभूतिवसमृद्धिं च सर्वान् निर्मितमेवात् गन्धद्वारान्दराभर्षान् नित्यपुष्पां परीषेत् ईश्वरे सर्वभूतानां तान्भवत्वयि श्री भवतु अलक्ष्मीर्मे नश्यतु मनसः काममाहु वादसत्यमशीमहि पशूनादं वासयमे कुले मातरं पद्ममालिनीम् आपस्तन्तु स्निग्धान् चिक्लेदवसमे गृहे निजदेवीं मातरं श्रियं वासयमे कुले आर्द्रां पुष्करिणीं पुष्पमालिनीं चन्द्रां हिमणीं लक्ष्मीं जातवेदो महावः आर्द्रा यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयम्। जय गौ माता, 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 जय गौ माता।